हाँ पाठक जी, हेलो। लाइव हो गया है। अखिल भुवन जन्मस्थेम भंगादिलीले विनत विविध भूतव्रातरक्षैकदीक्षे श्रुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ऋग्यजुः सामरूपाय वेदाहरणकर्मणे प्रणवोद्गीतवचसे महाश्वशिरसे नमः। परमादरणीयाः गुरवः ज्येष्ठाः कनिष्ठाश्च, सर्वप्रथमम् अहम् अत्र नाट्यशास्त्रानुसन्धानकेन्द्रस्य व्याख्यानमालायां संयुक्तान् सर्वानपि ज्येष्ठान् गुरुजनांश्च नौमि। कनिष्ठांश्च छात्रांश्चापि आशिषा संयोजयामि। एवमेव अत्र संयुक्तानां समेषामपि भवतां नाट्यशास्त्रानुसन्धानकेन्द्रपक्षतः अहं स्वागतम् अभिनन्दनं च व्याहरामि। बन्धवः, मदीयो विषयो वर्तते अद्यतनः नाट्यशास्त्रीयं रसस्वरूपम्। नाट्यशास्त्रं काव्यशास्त्रस्य विश्वकोशः आदिमः ग्रन्थश्च वर्तते काव्यशास्त्रे इतिहासे काव्यशास्त्रजगति इति भवन्तः सर्वथा विदन्ति। रस गुणालंकार रीति वक्रोक्ति प्रभृतीनां समेषाम् अपि काव्यशास्त्रीय तत्वानाम् उपजीव्यम् उत्सः भरतकृतं नाट्यशास्त्रम् एव वर्तते। अयं विश्वकोशः काव्यशास्त्रस्य उच्यते। तत् किमपि तत्त्वं नास्ति काव्यशास्त्रीयं यद् बीजरूपेण अत्र सन्निहितं न स्यात्। जानन्ति भवन्तः यत् नाट्यशास्त्रे
षट्त्रिंशत् अध्यायाः विलसन्ति। प्रत्यभिज्ञादर्शने शैवदर्शने काश्मीरी के षट्त्रिंशत् तत्वानि वर्तन्ते। तानि तत्वानि विवेचयितुं सूक्ष्मेक्षिकया षट्त्रिंशत् अध्यायाः अत्र कल्पिताः इति वदन्ति विज्ञाः। केचित् कथयन्ति यत् अत्र सप्तत्रिंशत् अध्यायाः अपि भवन्ति। भवतु नाम नाट्यशास्त्रम् अत्यन्तं महत्त्वपूर्णः ग्रन्थः वर्तते काव्यशास्त्रस्य। अत्र नास्ति काचित् संशीतिः। अत्र रससूत्रम् अधिकृत्य मया वक्तव्यं वर्तते। अतः रसस्य महत्त्वम् अवश्यमेव विचारणीयं। स्वयं महामुनिः भरतः नाट्यशास्त्रे षडिण्डिमम् उद्घोषयति यत् न हि रसादृते कश्चिदर्थः प्रवर्तते। रसादृते रसं विना कश्चनापि विभावादिः अर्थः न बुद्धौ स्फुरति। विभावादीनाम् अर्थानां स्फुरणाभावे कथम् अभिनयाः प्रवर्तेरन्, अभिनयाः स्युः। एवमेव चतुर्वर्ग फलप्राप्तिरूपं यत् प्रयोजनं वर्तते, यद्विषये इंगितं काव्य साहित्यदर्पणकृता विश्वनाथेन चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि, तर्हि सुखात् अल्पधियाम् अपि अपरिणत बुद्धीनां विनयानां राजपुत्रादीनां चतुर्वर्गफलप्राप्तिरूपं यत् प्रयोजनं भवति तत् प्रयोजनं रसं विना न सिद्ध्येत्। एवं काव्ये कवीनां, सामाजिकानां, नटानां किंच व्याख्यातॄणामपि मूलभूतम् उद्देश्यं रस एव भवति। रसस्य अभिव्यञ्जनेन एव कवीनां महाकवित्वलाभः भवति इति भवन्तः सम्यक् विदन्ति। कविकुलगुरुः कालिदासः कनिष्ठिकाधिष्ठितः सञ्जातः रसाभिव्यञ्जनया एव। एवमेव रसस्य अभिव्यक्तये एव नटस्य अभिनये प्रवृत्तिः भवति। रसेनैव काव्यम् उद्भूतं भवति इत्यपि भवन्तः विदन्ति। किंच काव्यप्रकाशकारेण मम्मटेन काव्यप्रकाशे यानि प्रयोजनानि प्रतिपादितानि काव्यस्य, तेषु सर्वप्रधानं मौलीभूतं प्रयोजनं
रसास्वाद एव वर्तते, रस एव वर्तते। येन रसास्वादाय एव कवीनां, पाठकानां, श्रोतॄणां काव्ये, नाट्ये च श्रवण दर्शनयोः प्रवृत्तिः भवति। सामाजिकानां रसास्वाद विवेचनाय एव नाट्यशास्त्रे यत् रससूत्रं प्रास्तावी आचार्य भरतेन, तत् अधिकृत्य वक्तृत्वात् परं, भाषणात् पूर्वं अहं रसशब्दार्थं विचारयितुम् इहे। रसशब्दः वेदोपनिषद, पुराण, महाभारतादि ग्रंथेषु किं बहुना निखिलेपि संस्कृतवाङ्मये विभिन्नेषु अर्थेषु प्रयुक्तो वर्तते। रसः स्वादे जले वीर्ये, श्रृंगारादौ विषे द्रवे, बोले रागे गृहे धातौ, तिक्तादौ पारदेपि च। रसशब्दस्य हैमकोशानुसारेण इमे अर्थाः भवन्ति। स्वादः, रसः स्वादः। जलं, रसो नाम जलं। वीर्यं, रसः शुक्रं। श्रृंगारादिः काव्यशास्त्रीयः रसः। विषं द्रवपदार्थः। बोलः, बोलो नाम औषधविशेषः आयुर्वैदिकः। रसो नाम रागः। रागं वयं शृणुमः तर्हि वदामः यत् रसः नायाति। यदि भवति स्वरभङ्गः तर्हि कथयन्ति रसज्ञाः यत् रसः न आस्वाद्यते। तर्हि रागेऽपि वर्तते। गृहे धातौ तिक्तादि रसाः भवन्ति। कट्वं लवण कटुकषाय तिक्ताः, मधुरां लवण कटुकषाय तिक्ताः षड्रसाः भवन्ति इति सर्वथा विदन्ति सहृदयाः। एवमेव उपनिषत् साहित्ये, वैदिक साहित्ये ब्रह्मणि, परमात्मनि रसशब्दः प्रयुक्तः। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्ति अभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्म। तो येन सर्वाणि भूतानि जातानि पालितानि पोषितानि च भवन्ति, अन्ते यत्र लीनानि भवन्ति तद् यद् ब्रह्म वर्तते स रस शब्दवाच्यम्। स परमात्मा रसशब्दवाच्यः, तद्ब्रह्म रसशब्दवाच्यम्। रसो वैसः, तैत्तिरीयोपनिषदि प्रत्यपादि रसो वैसः, स एव रसः परमात्मा सच्चिदानंद नंदस्वरूपः। तो रसः नाम परमात्मा, रसो वैसः। रसं ह्येवायं लब्ध्वा नंदी भवति। अयं जीवः रसम् एव लब्ध्वा रसरूपं परमात्मानम् एव अधिगत्य आनंदी भवति।
जद विषये नैषधीय चरिते इंगितम स जगत अधिगत्य जगत्यधीश्वरात् दथ मुक्तिं पुरुषोत्तमात् ततः इति श्रीहर्ष नैषधीय चरिते वदति। एवमेव अनेकेषु अर्थेषु रसशब्दः प्रयुक्तः तत्र नाट्य काव्ययोः रसशब्दः शृंगारादि रसार्थे प्रयुक्तः वर्तते। एवमेव रसशब्दस्य व्युत्पत्तिरपि अवश्यमेव विचारणीया, यतः विभावानुभावव्यभिचारी संयोगाद् रसनिष्पत्तिः इति रससूत्रोल्लेखानन्तरं रस इति कः पदार्थः उच्यते आस्वाद्यत्वात् इति प्रश्नः उत्थापितः महामुनिना भरतेन। तु व्युत्पत्तिदृष्ट्या रसशब्दस्य यावन्तः अर्थाः सन्ति संस्कृतवाङ्मये ते सर्वेपि अर्थाः ग्रहीतुं शक्यन्ते। यथा रस्यते आस्वाद्यते इति रसः, रस्यते आस्वाद्यते, रस्यते आस्वाद्यते इति रसः नाम परमात्मा। परमात्मा एव आस्वाद्यते, भक्तानाम् आस्वाद विषयः वर्तते परमात्मा। उक्तम समाधि निर्धूत मलस्य चेतसो निवेशितस्यात्मनि यत् सुखं भवेत् न शक्यते वर्णयितुं तदा गिरा स्वयं तदन्तःकरणेन गृह्यते। तरस्यते आस्वाद्यते इति रसः परमात्मा। मधुरः पदार्थः सोमरसः, सोमः गन्धः वा मधुः इत्यादयः पदार्थाः अनया व्युत्पत्त्या ग्रहीतुं शक्यन्ते। एवमेव रस्यते अनेन इति रसः इति व्युत्पत्त्या रसशब्देन शब्दः गृह्यते, शब्देन एव रसनं भवति। शब्दं विना, शब्दार्थौ विना रसस्य रसनं भवितुं नार्हति। अतएव रस्यते अनेन इति करणे प्रत्ययः वर्तते। तु शब्दः, रसः शब्दः। एवमेव रागः, निषादर्षभ, गान्धार, षड्जमध्यमधैवताः इत्यादयः ये रागाः सन्ति, उपरागाः सन्ति अनेके, भैरवी प्रभृतयः। तु रागः अपि गृह्यते रसशब्देन। एवमेव रसः शरीरं, रसशब्दस्य शरीरम् अपि अर्थः। एवमेव तृतीया व्युत्पत्तिः कर्तुं शक्यते। रसति रसयति वा रसः। रसति रसयति वा रसः इत्यनया व्युत्पत्त्या रसः नाम पारदः। पारदः मर्करी भवति, येन अनेकानि बहुमूल्यानि औषधानि निर्मीयन्ते आयुर्वेदे। एवमेव जलं रसति रसयति वा रसः, जलं धातुः द्रवः। तो रसति रसयति अर्थात् व्याप्यते, व्याप्नोति वा इति रसः। तो पारद जल धातु द्रवादयः अर्थाः अनया व्युत्पत्त्या
भवन्ति। एवमेव रसनं रसः आस्वादः चर्वणा वा रलयोरभेदः। तर्हि रसनं रसः रसं विना न लसति किमपि। महामुनिः प्रागेव उद्घुष्टवान् न हि रसादृते कश्चिदर्थः प्रवर्तते। तर्हि लसनं रसनं लसनं रसः रलयोरभेदः। एवं प्रथमा या व्युत्पत्तिः वर्तते रसते आस्वाद्यते इति रसः, किंच रसनं रसः इति अनया इति आभ्यां व्युत्पत्तिभ्यां चर्वणा आस्वादः अथवा शृंगारादिः रसः ग्राह्यः। एवं व्युत्पत्ति दृष्ट्या रसशब्दस्य नैके अर्थाः सम्भवन्ति इति सर्वथा जानन्ति भवन्तः। इदानीम् आचार्य भरतेन रसस्वरूपं यदुद्धृतं तत् वर्तते विभावानुभाव व्यभिचारी संयोगाद रसनिष्पत्ति। सूत्रमिदम् अधिकृत्य इदानीं विचारः क्रियते। अत्र विभावानुभाव व्यभिचारिभिः संयोगाद रसनिष्पत्तिः इति भवति अन्वयः। विभावाः के सन्ति, अनुभावाः के सन्ति, व्यभिचारिणश्च के सन्ति। तर्हि विभावानुभाव व्यभिचारी संयोगाद रसनिष्पत्तिः इति सूत्रे समागताः समेपि शब्दाः समानि अपि पदानि पारिभाषिकानि एव भान्ति। लोके रत्यादेः अंतःकरणे सहृदय सामाजिकानां सचेतसाम् अंतःकरणे सूक्ष्मदृष्ट्या वासनारूपेण विराजमानस्य रत्यादेः स्थायी भावस्य यानि लोके कारणानि भवन्ति। कारणानि अपि द्विविधानि प्रोक्तानि। आलम्बन कारणम् उद्दीपन कारणञ्च। आलम्बनं नायकादिः तमालम्ब्य रसोद्गमात्। नायक नायिकादीनि आलम्बन कारणानि भवन्ति। एवमेव रत्यादेः उद्दीपकानि यानि तत्त्वानि भवन्ति। उद्दीपनानि उद्दीपन कारणानि चंद्र चंद्रिका शून्यस्थान मधु मधुरितु मध्वर्तु प्रभृतीनि तत्त्वानि तानि उद्दीपन कारणानि उच्यन्ते। एवमेव तस्य रत्यादेः स्थायी भावस्य यानि कार्याणि भवन्ति कटाक्ष भुजाक्षेपादीनि तानि कार्याणि अथ च सहकारी कारणानि निर्वेदग्लानि शंका सूया मद मदादीनि लज्जा हर्षादीनि तानि एव यदि काव्ये नाट्ये वा वर्ण्यन्ते
तर्हि यानि रत्यादेः कारणानि नायक नायिकादीनि अथ च चंद्रचंद्रिकादीनि तानि एव विभावाः उच्यन्ते। किंच यानि कार्याणि भवन्ति रत्यादेः कटाक्षभुजाक्षेपादीनि तानि यदि नाट्ये काव्ये वा वर्ण्यन्ते तर्हि तानि अनुभावाः उच्यन्ते। विभावाः अनुभावाः विभावयन्ति सहृदय सामाजिकानां अंतःकरणे संस्कार रूपेण वासना रूपेण विराजमानान् स्थायिनः रत्यादीन् विभावयन्ति निष्पादयन्ति आस्वादयोग्यतां नयन्ति इति विभावाः। अनुभावाश्च अनुपश्चात् भवन्ति इति अनुभावाः कटाक्षभुजाक्षेप प्रभृतयः। किंच यानि सहकारीणि कारणानि भवन्ति रत्यादेः सहकारी कारणानि कानि भवन्ति हर्ष लज्जा प्रभृतीनि तानि संचारी पदेन संचारी भाव शब्देन उच्यन्ते। ते तानि संचारी भावाः। त एवं विभावानुभाव व्यभिचारिभिः संयोगाद यदा संयोगः भवति एतैः तर्हि संयोगाद रसनिष्पत्ति विभावानुभाव व्यभिचारी संयोगाद रसनिष्पत्ति। तो एतैः विभावानुभाव व्यभिचारिभिः सहृदय सचेतसाम् अंतःकरणे विराजमानः शाश्वतः यः स्थायी रूपः रत्यादिः भवति स्थायी भावः स एव यदा उद्बुद्धो भवति अभिव्यक्तो भवति तदा सस्थायी भावः एव रसताम् आपद्यते रसपदवाच्यो भवति रसत्वेनोच्यते। तदुक्तं मम्मटेन इदं रससूत्रम् उद्धृतं काव्यप्रकाशे तदनु स्वधिया व्याख्यातमपि एतत् कारणान्यथ कार्याणि सहकारीणि यानि च रत्यादेः स्थायिनो लोके तानि चेन्नाट्यकाव्ययोः विभावा अनुभावास्तत् कथ्यन्ते व्यभिचारिणः व्यक्तः सतैर्विभावाद्यैः स्थायी भावो रसः स्मृतः। तो एतैः विभावादिभिः सहृदयानाम् अभिव्यक्तः स्थायी भावः एव रसतां प्राप्नोति। स्थायी भावः एव रसः स्मृतः। एवं विभावानुभाव व्यभिचारिभिः विभावैः अनुभावैः व्यभिचारिभिः संयोगाद रसस्य निष्पत्तिः। तो अत्र संयोगात् इति निष्पत्तिरिति च शब्दद्वयं गभीरार्थं वर्तते। अतएव अस्य अनयोः द्वयोरपि पदयोः द्वयोरपि शब्दयोः व्याख्यान वैभिन्यात् नाट्यशास्त्रे चत्वारः अभिनवभारत्यां चत्वारः व्याख्यातारः नहीं पंच एकः अज्ञातनामा वर्तते कश्चित् पंच व्याख्यातारः प्रस्तुताः अभिनवभारत्याम् अभिनवगुप्तेन अभिनवभारत्यां षष्ठे अध्याये
एतत् रससूत्रं विवेचितं वर्तते। तो अत्र चत्वारः ये व्याख्यातारः विलसन्ति तेषु प्रथमो भवति, संक्षेपेण अहम् इदानीं वक्तुकामोऽस्मि, चतुर्षु अपि वादेषु रससूत्रम् अधिकृत्य ये चत्वारः वादाः सन्ति, उत्पत्तिवादः, अनुमितिवादः, भुक्तिवादः अथ च अभिव्यक्तिवादः इति चतुरः वादान् अधिकृत्य अहं संक्षेपेण विवरणं कर्तुम् इच्छामि। पश्चात् समयः अवसरः यदि लप्स्यते तर्हि सविस्तरमपि भविष्यति। तो उत्पत्तिवादस्य आचार्यः वर्तते भट्टलोल्लटः। भट्टलोल्लटः कथयति यत् ये विभावाः भवन्ति ललनोद्यानादयः, ललनाः प्रमदाः स्त्रियः नायिकाः, उद्यानादयः भवन्ति उद्दीपन विभावाः। तो विभावैः ललनोद्यानादिभिः आलम्बनोद्दीपन कारणैः रत्यादिको भावः जन्यते सामाजिक सचेतसाम्। रत्यादि भावः जन्यते, किन्तु अयं व्याख्याति यत् ये त्रेता युगस्य राम सीता दुष्यन्त शकुन्तलादयः पूर्वपुरुषाः सन्ति कृतयुगीनाः, तेषु एव रत्यादिकः भावः विभावादिभिः जन्यते। तो विभावादिभिः अत्र मते जन्यजनक भाव संबंधः वर्तते, अनुभावैः वर्तते गम्य गमक भाव संबंधः, अथ च व्यभिचारिभिः पोष्य पोषक भाव संबंधः इति संयोग शब्दस्य त्रयः अर्थाः अस्मिन् मते विलसन्ति। प्रथमोऽर्थः जन्यजनक भाव संबंधः, विभावादिभिः जन्यजनक भाव संबंधेन रत्यादिकः भावः जन्यते। अनन्तरम् अनुभावैः कटाक्षभुजाक्षेप प्रभृतिभिः कार्यैः प्रतीति योग्यः क्रियते, अर्थात् प्रतीति विषयो भवति रसः। अथ च व्यभिचारिभिः निर्वेदादिभिः सहकारिभिः ये सहकारिणः सन्ति तैः उपचितः पोष्य पोषक भाव संबंधेन परिपुष्टः उपचितः परिपुष्टः मुख्यया वृत्त्या मुख्यरूपेण रामादौ अनुकार्ये ये त्रेतायुगस्य पूर्वपुरुषाः अनुकार्याः सन्ति राम सीता दुष्यन्त शकुन्तलादयः, तेषु येषाम् अनुकरणं करोति नटः तेषु रसः प्रतीयते उत्पद्यते उत्पाद्योत्पादक भाव संबंधेन। अथ च रामादि पूर्वपुरुषाणाम् अनुकार्याणाम् रूपतानुसंधानात् नर्तकेपि स रसः प्रतीयते।
तो एवं संक्षेपतो यदि उच्येत तर्हि विभावानुभाव व्यभिचारिभिः संयोगात् उत्पाद्योत्पादक भाव संबंधात् रसस्य श्रृंगारादेः निष्पत्ति उत्पत्ति इत्यर्थः। एवं भट्टलोल्लटः अनुकार्ये रसस्य उत्पत्तिं स्वीकरोति रामादौ, किंच नटेपि तद्रूपतानुसंधानात्, किंतु रामादिषु ये न सन्ति साम्प्रतं तेषु कथं रसः उत्पद्येत। तो अत्र अयं दोषः यत् त्रेतायुगीनाः ये राम सीता दुष्यन्त शकुन्तलादयः अनुकार्यपुरुषाः सन्ति तेषु रसोत्पत्तिः स्वीक्रियते। सामाजिकानाम् अत्र किमपि स्थानं नास्ति। रसं तु सामाजिकाः आस्वादयन्ति, किंच अनुकार्याः ये सीताराम दुष्यन्त शकुन्तलादयः सन्ति ते साम्प्रतं जगति न विद्यन्ते, तर्हि कथं तेषु रसः उत्पद्येत। तो एवं अनेके दोषाः टीकाकृद्भिः उद्भाविताः सन्ति। अतएव शंकुकेन अनुमितिवादः प्रवर्तितः। शंकुकः कथयति यत् विभावानुभाव व्यभिचारी संयोगाद रसस्य निष्पत्तिः अर्थात अनुमितिः भवति। ज्ञानं तावत् चतुर्विधं भवति। चतुर्विधं ज्ञानं भवति। सम्यक् ज्ञानं, मिथ्या ज्ञानं, संशय ज्ञानं, सादृश्य ज्ञानं। तो एभ्यः ज्ञानेभ्यः विलक्षणं किंचित् ज्ञानं भवति। विलक्षणा काचित् प्रतीतिः भवति चित्रतुर्गादि न्यायेन। राम एवायम्, अयमेव रामः इति सम्यक् ज्ञानं। न रामोऽयम्, अयं रामः नास्ति इति औत्तरकालिके बाधे अयं रामः अस्ति इति एवं मिथ्याज्ञानं। रामः स्याद्वा न वायम् इति, रामः अस्ति अथवा नास्ति रामः। तो संशयज्ञानम्। एवमेव रामसदृशः अयं नटः यः वर्तते स रामसदृशः वर्तते। तर्हि एताः याः प्रतीतयः भवन्ति चतस्रः, सम्यक् मिथ्या संशय सादृश्य रूपाः, ताभ्यः प्रतीतिभ्यः भिन्नया विलक्षणया चित्रतुर्गादि न्यायेन जायमानया प्रतीत्या। चित्रतुर्गादि न्यायः भवति चित्रे यः तुरगः दृश्यते स तुरगः यः भवति स तस्य तुरगस्य चित्रे यत् ज्ञानं भवति तद् ज्ञानं न सम्यक् ज्ञानमस्ति, न वा मिथ्या ज्ञानमस्ति, न वा सादृश्य ज्ञानमस्ति,
न वा संशयज्ञानमस्ति। चित्रतुर्गादिन्यायेन अयं रामः अस्ति इति यदा नटः रंगमंचे आंगिक वाचिक सात्विकादिभिः अभिनयैः प्रस्तौति नाट्यं, तदा स चित्रतुर्गादिन्यायेन रामः अयम् इत्येवं रूपेण गृह्यते। किंच स एतदर्थम् अत्यन्तम् अभ्यासं करोति, काव्यस्य अनुसंधानं तद्बलात् ये विज्ञाः भवन्ति तेभ्यः शिक्षाम् आदाय अभ्यासेन स्वकीयम् अभिनयं निर्वर्तयति। तेन स्वकार्य निर्वर्तनेन प्रकटनेन नटेन ये कारण कार्य सहकारिणः ये उपस्थाप्यन्ते ते यद्यपि कृत्रिमाः भवन्ति, ते वास्तवाः न भवन्ति, किन्तु तैः कृत्रिमैः अपि ते कृत्रिमाः अपि कारणकार्यसहकारिणः कृत्रिमाः न मन्यन्ते, तथा न अभिमन्यमानैः। किं व्यपदिश्यन्ते, केन रूपेण व्यपदिश्यन्ते? तर्हि कथयति यत् विभावादि शब्देन ते उच्यन्ते। तैः संयोगाद अर्थात गम्य गमक भाव रूपात संबंधात, गम्य गमक भावो नाम अनुमाप्यानुमापक भाव संबंधः, अनुमाप्यानुमापक भाव संबंधात रसः अनुमीयमानः भवति। तो अनुमीयमानः रसः भवति, अनुमान प्रकारः कः? तर्हि दुष्यन्तः शकुन्तला विषयकरतिमान्, दुष्यन्तः शकुन्तला विषयकरतिमान् तदुद्देश्यक विलक्षण कटाक्षादिमत्वात्, शकुन्तला दुष्यंत विषयकरतिमती तदुद्देश्यक विलक्षण कटाक्षादिमत्वात्। तो एवं अनुमाप्यानुमापक भाव संबंधात संयोगाद, अनुमाप्यानुमापक भाव संबंधात अनुमीयमानः अनुमीयमानः भवति रसः। किन्तु अनुमान विषयः यः भवति स चमत्कारजनकः न भवति। तर्हि कथयति यत् अनुमीयमानः अपि वस्तुसौन्दर्यबलात् स रसनीयः भवति, रसनीयः भवति, आस्वादनीयः भवति। अन्य धूमात् बहनेरनुमानतो विलक्षणः भवति, रसनीयत्वेन अन्यानुमीयमानविलक्षणः अन्यानुमीयमानविलक्षणः भवति। धूमात् यथा बहनेरनुमानं भवति तथा न भवति रसानुमिति। तो स्थायित्वेन संभाव्यमानः रत्यादिः भावः, स्थायी रूपेण संभाव्यमानः रत्यादिः भावः तत्र नटे किंच अनुकार्ये असन्नपि यद्यपि न भवति तथापि सामाजिकानां वासनया, सामाजिकानां संस्कारेण, सूक्ष्म संस्कारेण स रसः चर्व्यमाणः भवति, चर्व्यते। तो एवं अनुमीयमान पक्षः वर्तते एतस्य शंकुकस्य। अयं पक्षः न साधीयान्, यतः रसस्य प्रत्यक्षता भवति,
सहृदयाः रसं प्रत्यक्षीकुर्वन्ति, साक्षात् कुर्वन्ति, तर्हि यतः रसस्य साक्षात्कारः भवति, अनुमानं तथा चमत्कारी न भवति। अतः कृत्रिमैः सामाजिकानां रसास्वादनं भवति इति कथनं किंच साक्षात्कारात्मकस्य रसस्य अनुमानं कथं स्यात् इति नैके दोषाः उद्भाविताः टीकाकर्तृभिः। अतएव पश्चाद्वर्तिना भट्टनायकेन सर्वे अपि ये वादाः, उत्पत्तिवादः, अनुमितिवादः, किंच अभिव्यक्तिवादः, ते सर्वेपि वादाः निरस्ताः, खण्डिताः। भट्टनायकः कथयति यत् ताटस्थ्येन रसप्रतीतिः न भवति। तटस्थः यः भवति नटः तो नटे रसस्य ताटस्थ्येन प्रतीतिः भवितुं नार्हति। आत्मगतत्वेनापि यः पूर्वपुरुषः वर्तते, अनुकार्यः, राम सीता दुष्यन्त शकुन्तलादिः, तद्गतत्वेनापि रसः न अनुमीयते। प्रतीयते नाम अनुमीयते। तनुमीयमानपक्षः प्रथमतः एव खण्डितः आचार्येण भट्टनायकेन। पुनः भट्टलोल्लटस्य उत्पत्तिवादमपि असौ अखण्डयत्। नोत्पद्यते इति वचनेन। नोत्पद्यते रसस्य उत्पत्तिरपि न भवति, नाभिव्यज्यते अभिव्यक्तिरपि न भवति। तर्हि किं भवति? अयं प्रश्नः जागर्ति। तर्हि असौ कथयति यत् काव्ये त्रयो व्यापाराः भवन्ति। अभिधा व्यापारः, किंच भावकत्वव्यापारः, भोजकत्वव्यापारश्च। अभिधया शब्दार्थप्रतीतिः भवति, किंच भावकत्वव्यापारेण विभावादीनां साधारणीकरणं भवति। इदं प्रथमतया काव्यशास्त्रेतिहासे आचार्यभट्टनायकेन साधारणीकरणम् उद्भाव्य रसास्वादने या समस्या, तां समस्यां दूरीकृतवान्। साधारणीकरणं नाम, साधारणीकरणम् उच्यते अथवा विभावनं, भावकत्वं वार्ता एका एव वर्तते। साधारणीकरणं नाम जनरलाइजेशनम्। ये दुष्यन्त शकुन्तला सीता रामादयः अनुकार्याः भवन्ति, येषां नटेन रङ्गमञ्चे अनुकरणं विधीयते, ते पूज्याः सन्ति। पूज्येषु अगम्यात्वज्ञानेन कथं रसास्वादः स्यात्? सीता शकुन्तलादयः पूज्याः सन्ति, राम दुष्यन्तादयः पूज्याः सन्ति। तर्हि एतस्य समाधानाय आचार्येण भट्टनायकेन साधारणीकरणम् उद्भावितं। यत् ये
दुष्यंत शकुंतलादयः रंगमंचम अधितिष्ठन्ति ते तेषां भावकत्व व्यापारेण साधारणीकरणं भवति। ते तेषां दुष्यन्तत्वं तत्र साधारणीकरण व्यापारेण विनश्यति। दुष्यन्तत्वं शकुन्तलायाः शकुन्तलात्वं साधारणीकरण व्यापारेण नश्यति। एवं साधारणीकृताः दुष्यन्त शकुन्तलादयः नायक नायिका रूपेण उपतिष्ठन्ते नाट्ये। तो एवं भावकत्व व्यापारेण साधारणीकरणं भवति विभावादीनां। तेन भावकत्व व्यापारेण स्थायी यः भवति स भाव्यते, भाव्यमानः भवति। तो कथं भुज्यते स रसः? तो कथयति सत्वोद्रेक प्रकाशानंद मय संविद विश्रांति सतत्वेन भोगेन भोजकत्व व्यापारः भवति कश्चन एतस्य मते। यत् सत्वस्य उद्रेकेण सत्वस्य रजस्तमसी अभिभूय यदा सत्वम् उद्रिच्यते, सत्वम् उद्रिक्तं भवति, सत्वोद्रेकाद् अखण्डस्व प्रकाशानंद चिन्मयः। सत्वोद्रेकात् अखण्डः स्वप्रकाशानंद चिन्मयः स्वयं प्रकाशते रसः। अथ च आनंदमयः चिन्मयः ज्ञानमयः वर्तते स रसः। वेद्यांतरस्पर्श शून्य रसास्वाद दशायां रसव्यतिरिक्तानां पदार्थानां स्पर्शः अपि न भवति, स्पर्श शून्यता भवति घटपटादीनां। ब्रह्मास्वाद सहोदरः स ब्रह्मास्वाद सहोदरः ब्रह्मास्वाद सदृशः भवति रसः। एवं लोकोत्तर चमत्कार प्राणः, लोकोत्तर चमत्कारः एव प्राणः यस्य वर्तते। करुणादावपि रसे अपि सचेतसां सुखमेव अनुभूयते, तत्र सचेतसाम् अनुभवः एव प्रमाणं वर्तते। तो सत्वोद्रेकादखण्डस्व प्रकाशानंद चिन्मयः वेद्यांतरस्पर्श शून्यः ब्रह्मास्वाद सहोदरः लोकोत्तर चमत्कार प्राणः कैश्चित् प्रमातृभिः सहृदयैः सामाजिकैः स्वाकारोद अभिन्नत्वेन अयं रसः आस्वाद्यते इति आस्वादन प्रकारः कश्चित् विश्वनाथेन सुनिपुणं निरूपितः अधि साहित्य दर्पणम्। तो सत्वोद्रेकात् प्रकाशानंदमय संविदजा भवति ज्ञानम् संविदः विश्रांतिः नाम अंतिम परिणति यत् प्राप्य न कुतश्चित् गमनं किमपि चिन्तनं वा अपेक्षितं भवति, तो परम विश्रामः प्राप्यते। तो परम विश्रांतिः विश्रांति सतत्वेन सदृशेन भोगेन भोग व्यापारस्य भोजकत्व व्यापारस्य इदं स्वरूपम् उपस्थापितं वर्तते। तो भोगेन भुज्यते इति भट्टनायकः इति भट्टनायकः। त एवं भट्टनायकस्य मते विभावानुभाव व्यभिचारिभिः संयोगात् भोज्य भोजक भाव संबंधात् रसस्य निष्पत्तिर्नाम भुक्तिः भवति। अत्रापि दोषाः उद्भाविताः आचार्यैः यत् अत्र अभिधा व्यापारस्तु सर्वसमादृतः वर्तते, किंतु भावकत्व व्यापारः तथा भोजकत्व व्यापारः न केषामपि अभिमतः।
द्वयोः नवीनव्यापारयोः कल्पनात् अयम् अस्मिन् मते अपि अनादरः आचार्यैः प्रदर्शितः, स्पष्टीकरणं न कृतम्। तो एवं साधारणीकरण व्यापारस्तु अस्य युगान्तरकारी आविष्कारः वर्तते, यो हि सर्वैरपि पश्चाद्वर्तिभिः काव्यशास्त्रिभिः सहर्षम् अंगीकृतः। अभिनवगुप्तेनापि काव्यशास्त्रं ऋणं धारयति आचार्यस्य भट्टनायकस्य साधारणीकरणव्यापाराय। तो अभिनवगुप्तः अनन्तरं स्वकीयं मतम् अभिव्यक्तिवादरूपेण प्रास्तौत्। इदानीं कियान् कालः वर्तते इति मया न ज्ञायते, किन्तु यथा भवतु अग्रे सारयामि। तर्हि अभिनवगुप्तः अभिव्यक्तिवादस्य प्रवर्तकः वर्तते। स यथारूपं साधारणीकरणं स्वीकृतवान्। तर्हि लोके ये प्रमदादयः सन्ति तैः प्रमदादिभिः स्थायी अनुमानेभ्यासपाठवतां सामाजिकानाम् इत्यत्र अन्वयः वर्तते, पश्चात् वर्तते सामाजिकानां वासनात्मतया स्थितः। तर्हि स्थायिनः अनुमाने ये अभ्यासपाठवन्तः सन्ति सामाजिकाः सहृदयाः, तेषां काव्ये नाट्ये च तैः एव कारणत्वादिपरिहारेण कारणानि नृत्यादेः कारणानि विभावाः, कार्याणि अनुभावाः, किंच सहकारी कारणानि व्यभिचारी भावाः। तो कारणत्वादिपरिहारेण विभावनादि व्यापारवत्वात् तत्र विभावनम् अनुभावनं संचरणं व्यापारः भवति। तैः विभावादि व्यापारैः विभावनादि व्यापारवत्वात् अलौकिक विभावादि शब्द व्यवहार्यैः रत्यादिः रतेः कारणानि लौकिकानि, कार्याणि लौकिकानि, सहकारी कारणानि लौकिकानि, किन्तु अलौकिक विभावनादि व्यापारवत्वात् ते अलौकिक विभावादि शब्दैः व्यवह्रियन्ते, अलौकिक विभावादि शब्द व्यवहार्यैः। तर्हि साधारणीकरणस्य प्रकारः प्रस्तुतः। मम एव एते विभावादयः मम एव सन्ति। सामाजिकानां भवति मम एव एते, शत्रोरेव एते, न मम एव एते, न शत्रोरेव एते। हो गए बड़ा अच्छा। न शत्रोरेव एते, न तटस्थस्य एव एते, न ममैव एते, न शत्रोरेव एते, न तटस्थस्य एव एते इति संबंध विशेष स्वीकार परिहार नियमानध्यवसायात् साधारण्येन प्रतीतैः अभिव्यक्तः सामाजिकानां वासनात्मतया स्थितः रत्यादिकः नियत प्रमात्रिकतत्वेन स्थितः अपि साधारणोपायबलात् व्याख्यानं क्रियेत तर्हि भूयान् समयः गच्छेत्। तो एवं रसः संक्षेपेण यदि उच्यते तर्हि अभिनवगुप्तस्य मते
विभावानुभाव व्यभिचारिभिः संयोगात् नाम व्यंग्य व्यंजक भाव संबंधात् रसस्य निष्पत्तिः अर्थात अभिव्यक्ति भवति। तो अस्य अभिव्यक्तिवादः वर्तते प्रसिद्धः। एतन्मते रसः अलौकिकः कार्यः वक्तुं न शक्यते, न च ज्ञाप्यः एव वक्तुं शक्यते। यतः लौकिकानि कारणानि द्विविधानि एव भवन्ति, कारणानि अथ च ज्ञापकानि, कारकानि ज्ञापकानि, कारणानि नहीं, कारकानि ज्ञापकानि च। तो कार्यः वक्तुं न शक्यते रसः, यतः विभावादि विनाशेपि तस्य संभव प्रसंगः स्यात्। विभावादीनां विनाशः भवति, यथा घटः भवति कार्यरूपः, तर्हि घटस्य यत् कारणं भवति कुलालादिः स विनश्यति, कुलालः म्रियते, कुम्भकारः, तथापि घटः तिष्ठति। तो विभावादि विनाशे अपि तस्य संभव प्रसंगः स्यात्। किन्तु रसे तु तथा नास्ति। रसे यदा विभावादि नाशः भवति तो विभावादि नाशे सति रसस्यापि नाशः भवति। एवमेव ज्ञाप्यः अपि न स्यात्। एवं स रसः अलौकिकः, अलौकिकत्वम् अपि साधितं वर्तते। भूयान् कालः व्यतीतः। इदानीम् अहं कांश्चन संक्षेपेण आवश्यकतत्त्वविशेषान् अत्र उपस्थापयितुम् इच्छामि, यद्यपि समयः भूयान् सञ्जातः। तो विभावानुभाव व्यभिचारी संयोगाद् रसनिष्पत्तिः। अत्र दृष्टान्त दार्ष्टान्तिकाभ्याम् अस्य स्वरूपं प्रकाशितम्। यथा कथयति, यथा नाना व्यंजनौषधि द्रव्य संयोगाद् रसनिष्पत्तिर्भवति। दृष्टान्तः वर्तते। नाना व्यंजनौषधि द्रव्य संयोगाद् रसनिष्पत्तिर्भवति, यथा हि गुडादिभिर्द्रव्यैः व्यंजनैः औषधिभिश्च षाड्वादयः रसाः निवर्तन्ते। षाड्वः अस्ति कश्चन रसविशेषः। षड्भिः निष्पद्यते इति षाड्वः पंचभिराख्यातः। षड्भिस्तु षाड्वः स्मृतः। तो षाड्वः मन्ये रूढशब्दः वर्तते। षाड्वः कश्चन पेयविशेषः, रसविशेषः वर्तते। तो यथा नाना व्यंजन औषधि द्रव्य संयोगाद् रसनिष्पत्तिः भवति, तथा नाना व्यंजनौषधि संयोगाद् रसनिष्पत्तिर्भवति, यथा हि गुडादिभिर्द्रव्यैः व्यंजनैः औषधिभिश्च षाड्वादयः रसाः निवर्तन्ते, तथा नाना भावोपगताः अपि स्थायिनः भावाः रसत्वम् आप्नुवन्ति। तो अत्र दृष्टान्तेन दाष्टान्तिकः यः वर्तते रसः स सूचितः। यथा नाना व्यंजनानि भवन्ति षाड्वरसे, औषधयः भवन्ति, गुड प्रभृतीनि द्रव्याणि भवन्ति, तथा अत्र विभावानुभाव व्यभिचारिणः भवन्ति। विभावः तो स्थायी भावः यः भवति स लौकिकः भवति, किन्तु रसः स्थायी भावः यदा
रसताम आपद्यते तदा स लोकोत्तरः उच्यते। तो त्रयः पदार्थाः सन्ति, विभावः, अनुभावः, व्यभिचारी भावः। तो विभावानुभाव व्यभिचारिभिः विभावानुभाव व्यभिचारिभिः यथा रसनिष्पत्तिः भवति, षाडवादिः रसः भवति, तथैव भवति यथा नाना व्यञ्जनौषधि द्रव्य संयोगाद् रसनिष्पत्तिर्भवति। यथा रसनिष्पादने जलं भवति, तत्र गुड प्रभृतयः पदार्थविशेषाः द्रव्यविशेषाः निक्षिप्यन्ते, तथैव विभावेन व्यञ्जनेन अथ च अनुभावेन व्यञ्जनैः गुडादिभिः द्रव्यैः व्यञ्जनैः ओषधिभिश्च अत्रापि त्रयः सन्ति। तो षाडवादयः रसाः यथा निवर्तन्ते निष्पाद्यन्ते तथा नानाभावोपगताः, नानाभावाः ये सन्ति विभावानुभावव्यभिचारिणः तदन्विताः तदुपगताः अपि स्थायिनः भावाः रसत्वम् आप्नुवन्ति। तो दृष्टान्तः दाष्टान्तिकञ्च यथा हि नाना व्यञ्जन संस्कृतम् अन्नं भुञ्जानाः त्रयः इतः सन्ति त्रयः ततः सन्ति। तो नाना व्यञ्जन संस्कृतम् अन्नं, नाना व्यञ्जनैः संस्कृतं यत् अन्नं भवति तद् अन्नं भुञ्जानाः रसान् आस्वादयन्ति सुमनसः सहृदयाः पुरुषाः हर्षादींश्च अधिगच्छन्ति लोके। तथा दार्ष्टान्तिकं ददाति यत् नानाभावाभिनयव्यञ्जितान्, नानाभावाः ये सन्ति विभावानुभावव्यभिचारिणः, तो नानाभावैः विभावानुभावादिभिः व्यञ्जितान् वागङ्गसत्वोपेतान् वाचिक आंगिक सात्विकादिभिः युतान् स्थायी भावान् आस्वादयन्ति सुमनसः प्रेक्षकाः हर्षादींश्च अधिगच्छन्ति। तो एवं दृष्टान्त दार्ष्टान्तिकाभ्यां रसः व्याख्यातः वर्तते। भूयान् कालः व्यतीतः, एतदेव अनुवंश्यश्लोकाभ्यां स्पष्टीकृतं। यथा बहुद्रव्ययुतैः व्यञ्जनैः बहुभिर्युतम् आस्वादयन्ति भुञ्जानाः भक्तं भक्तविदो जनाः। भक्तस्य आस्वादं ये जानन्ति, तो तत्र सम्मिलितैः नाना विध द्रव्ययुतैः व्यञ्जनैः युतं भक्तं भुञ्जानाः यथा आस्वादयन्ति तथा भावाभिनय संबद्धान् स्थायी भावांस्तथा बुधाः आस्वादयन्ति मनसा तस्मान्नाट्यरसाः स्मृताः। भावाभिनय संबद्धान् स्थायी भावान् बुधाः आस्वादयन्ति। अत्र एकं तत्त्वं वर्तते यत् लौकिकं यत् भक्तं वर्तते तत् मनः संयुक्तेन इन्द्रियेण रसनेन्द्रियेण आस्वाद्यते, किंच केवलेन मनसा एव रसः आस्वाद्यते। तो एवं बहु किंचित् विचारितं वर्तते। अन्ते एकां कारिकाम् उद्धृत्य अहं समापयितुम् इच्छामि। बहु किंचित् वर्तते किन्तु समयः व्यतीतः। यथा बीजात् भवेत् वृक्षो, वृक्षात् पुष्पं फलं यथा।
तथा मूलं रसाः सर्वे तेभ्यो भावाः व्यवस्थिताः। बीजात् यथा वृक्षः भवति, वृक्षात् पुष्पं भवति, फलं भवति, येन प्रकारेण तेनैव प्रकारेण रसाः एव मूलं वर्तते। रसेभ्यः एव सर्वे भावाः व्यवस्थिताः भवन्ति इति एतावदेव उक्त्वा अहं स्वकीयां वाणीं विरमयामि। बहु किञ्चित् आवश्यकं मया बिन्दुजातं न स्पृष्टम् इति खेदम् अनुभवामि। पश्चात् लब्धे अवसरे तान् बिन्दून् स्प्रष्टुं शक्ष्यामि, पारयिष्यामि इति भावयामि। मह्यम् अवसरं दत्तवते नाट्यशास्त्रानुसन्धानकेन्द्रस्य निदेशकवर्याय एवं राष्ट्रीयसंस्कृतसंस्थानस्य निदेशकमहोदयाय भूयसः धन्यवादान् कृतज्ञताञ्च प्रकटय्य अहं स्वीयां वाणीं विरमयामि। जयतु संस्कृतं, जयतु भारतं, विजयतां केन्द्रीयसंस्कृतविश्वविद्यालयः। धन्यवादाः, नमस्काराः।